ओम श्री गणेशाय नमः। अथ श्री हनुमद्रक्षास्तोत्र। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्यां यः सुकृती पठेत् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु
जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः
नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु
कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु
भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षाम्यः सुकृती पठेन् सदीर्घायुः सुखी पुत्री बलवान् बुद्धिमान्
बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित। ओरोपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः।
हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ओरो पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्।
ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनि श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनि श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनि श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः
करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति
घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा
रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्ति समन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्र प्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मण प्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित ओरोपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्ष्याम्यः सुकृती पठेन् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्।